श्री गुरुभ्यो नमः। केंद्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरेण आयोजितायां दिनद्वयव्यापिन्यां राष्ट्रीय संगोष्ठ्यां वयं समवेताः स्मः। अत्र विषयः अस्ति संगोष्ठ्याः संस्कृतकाव्यानि साम्प्रतिक समाजोपयोगः इति। लोकोत्तर वर्णन निपुण कविकर्म काव्यमिति प्रसिद्धं खलु। काव्य समाजयोः मध्ये कश्चन सम्बन्धः वर्तते। तत्र प्राणिनां समूहः समजः इति उच्यते, मनुष्याणां समूहः समाजः इति उच्यते। अतः काव्येपि समाजः अस्ति, समाजेपि काव्यमस्ति। अतः उभयोः काव्य समाजयोः सम्बन्धः कः इति अस्यां गोष्ठ्यां चर्च्यते। तदर्थं प्राचीन उक्तिः अपि अस्ति, काव्यशास्त्र विनोदेन कालो गच्छति धीमताम् इति। अतः अद्य काव्यशास्त्र विनोदः अत्र भवति, वयं सर्वे आनन्दं प्राप्नुमः। अतः अस्याः सभायाः सभाध्यक्षाः समागताः वर्तन्ते, आचार्याः हंसजरजावर्याः। एवमेव मुख्य अभ्यागतत्वेन समागताः वर्तन्ते, आचार्याः तिरुमलाचार्य अपि कुलकर्णीवर्याः। एवमेव साहित्य विद्याशाखायाः समन्वयकाः वर्तन्ते, आचार्याः राघवेन्द्रभट्टाः। एतान् सर्वान् निवेदयामि, दीपप्रज्वलनेन अस्य कार्यक्रमस्य उद्घाटनं कुर्वन्तु इति। फोटो निमित्तं किञ्चित् विनय कोम्पल्ली सर एवम् आगच्छन्तु। जातं, धन्यवादः। निर्विघ्नेन परिसमाप्तिः भवतु इति आदौ वैदिक प्रार्थनां कुरुतः अमोघ वर्ष सुधन्वौ तयोः आह्वानं करिष्यामि। ओम श्री गुरुभ्यो नमः। हरिः ओम। अग्निमीळ पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम् अग्निः पूर्वेभिर्ऋषिभिरेड्यो नूतनैरुता स देवाङ्गेह वक्ष्यते अग्निना रयिमश्नभत्पोषमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसे स इद्देवेषु गच्छते अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसे तवेतत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तरुधिया वयं नमो भरन्त एमसे राजन्तमध्वराणां गोपामृतस्य देदिविं वर्धमानं स्वेदमे स नः पितेव सूनवेग्ने सूपायनो भव
सजस्वानः स्वस्तये हरिः ओम् सुधन्व अमोघवर्षयोः कृते धन्यवादः। इदानीं लौकिकप्रार्थनां करोति लया ताम् आह्वय। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। लयायै धन्यवादः। इदानीम् आगतानां सर्वेषां स्वागतं कृत्वा प्रास्ताविकं च प्रस्तुवन्ति साहित्यविद्याशाखायाः समन्वयकाः आचार्याः राघवेन्द्रभट्टवर्याः। तान् तदर्थम् आह्वये। श्रुतिशास्त्रसमग्रार्थप्रत्ययप्रेप्सुमात्मजम् अव्यादव्ययवात्सल्यवाराशिशङ्करो गुरुः अव्यादव्ययवात्सल्यवाराशिशारदातनुः। श्रीगुरुभ्यो नमः। एतस्मिन् शुभे अवसरे उद्घाटनसत्रस्य आध्यक्ष्यं वहन्तः प्रसिद्धाः दैवज्ञाः आचार्याः हंसधर झावर्याः अस्य परिसरस्य निदेशकाः। एतस्य कार्यक्रमस्य उद्घाटनं विधाय अस्मान् उद्बोधयितुं समागताः विद्वांसः आचार्याः तिरुमल कुलकर्णी महाभागाः। एतस्य कार्यक्रमस्य संयोजकाः आचार्याः विनय कुम्पेल्लिवर्याः, संचालकाः संयोजकाः श्रीकरवर्याः, समवेताः प्रतिभागिनः, परिसरस्य छात्राः, राष्ट्रीयसङ्गोष्ठी समायोज्यमाना वर्तते। संगोष्ठ्याः विषयः भवति संस्कृतकाव्यानि साम्प्रतिकसमाजोपयोगः। महान् प्रश्नः तदा तदा श्रूयते, काव्यानां कः उपयोगः? काव्यशास्त्रज्ञाः जानन्ति, साहित्यं ये पठन्ति छात्राः तेपि काव्यप्रयोजनं पठन्ति, किन्तु समाजे अयं प्रश्नः भवति, किं साहित्याध्ययनस्य प्रयोजनं, किं काव्यानाम् अध्ययनेन समाजे उपयोगः इति भूयान् प्रश्नः भवति। तत्समकाले एव एवमपि शृणुमः, अनर्थाभिधायित्वात् नोपदेष्टव्यं काव्यम्, अश्लीलार्थाभिधायित्वात् नोपदेष्टव्यं काव्यम् इत्याद्यपि पूर्वपक्षाः इत्यादयः सन्ति। तर्हि साहित्यविदाम् उत्तरदायित्वं भवति अत्र सिद्धान्तकथनाय। सिद्धान्तकथनं साहित्यविदाम् उत्तरदायित्वं भवति। अश्लीलार्थ प्रतिपादकानि काव्यानि काव्यत्वेन न परिगण्यन्ते,
सुपुरुषचरितानि काव्यानि यानि भवन्ति समाजोपयोगीनि समाजे सन्मार्गोपदेशकानि भवन्ति तेषां काव्यानाम् अध्ययनम् अवश्यं विधेयम् इति साहित्यमर्म साहित्यविद्भिः प्रतिपादनीयं। तदा तदा इयं जागर्या समाजे भवेत्। अतः निष्प्रयोजकम् इदं कार्यं वाल्मीकिप्रभृतिभिः मुनिभिः न प्रवर्तितं। तैः अतिक्रान्तदर्शिभिः कालत्रयज्ञैः यदि एतादृशः काव्यमार्गः प्रवर्तितः काव्योपदेशः कृतः तर्हि महदस्ति प्रयोजनम् इत्यवगत्य काले काले काव्यानां सारः काव्येषु उपदिष्टं तत्त्वम् अस्माभिः आलोडनीयम् आकलनीयं समाजे तत्प्रचारश्च करणीयः। अन्यथा केवलं कक्षाप्रकोष्ठपर्यन्तमेव एकस्य तिष्ठति कवेर्गृह एव काव्यम् इत्युक्तरीत्या केवलं कस्यचन गृहे एव अथवा साहित्यछात्रस्य मनसि एव हृदये एव काव्यं स्थित्वा जीर्णतां याति। कविकुलगुरुप्रभृतयः महान्तः महाकवयः बभूवुः अद्यापि ते कीर्तिकायाः विराजन्ते इत्युक्ते इयं सुमहती परम्परा लोकोद्धाराय समाजोद्धाराय एव प्रवर्तितः इति अस्माभिराकलनीयम्। एतदुद्देश्येन केन्द्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरीय साहित्य विद्या शाखा इमां संगोष्ठीं दिनद्वयव्यापिनीम् आयोजयति। अत्र रामायणात् अद्य यावत् यानि काव्यानि एतदुद्देश्येन उच्यते खलु परिवड्डै विण्णाणं संभाविज्जै जसो विडप्पन्ति गुणाः सुपरिअं श्रूयते सुपुरुषचरितम् इति प्रवरसेनः कथयति। काव्यस्य लाभः कः लोकं प्रति इति सेतुबन्ध प्राकृत काव्य रचनावेलायाम् आदौ सः कथयति। परिवर्धते विज्ञानं संभाव्यते यशः विसर्पन्ति गुणाः श्रूयते सुपुरुषचरितम्। तर्हि मुख्यतया अस्माभिः अवधेयं परिवर्धते विज्ञानं। काव्यं विशिष्टं ज्ञानं वर्धयति। काव्यगतं ज्ञानं विलक्षणतया तत्पाठकैः आसादयितुं शक्यते। अतः तस्य काव्यमार्गस्य विज्ञानवर्धकत्वम् उपपादितमस्ति। एवमेव सुपुरुषचरितम्। अतः अत्र अनर्थाभिधायित्वम् इति यः आक्षेपः सः निरस्तः भवति। सुपुरुषचरितप्रतिपादनमेव काव्यं करोति। रामादीनां चरित्रं ज्ञात्वा रामादीनाम् आचरणं चरित्रं नाम इदमस्माभिः आकलनीयं। सुपुरुषचरितम् इत्युक्ते भारतीयैः प्राचीनैः इतिहासः काव्यरूपेण लिखितः। अतः भारतीयाः भारतीयम् इतिहासं यदि ज्ञातुमिच्छन्ति, भारतीयम् इतिहासरहस्यं यदि बोद्धुं वा इच्छन्ति तर्हि काव्यमेव शरणीकरणीयं। काव्यं पुराणञ्च शरणीकरणीयम्। अत्र केवलं डाटा कलेक्शन् इति उद्देश्यं नासीत्। कोलोनियल् कालः यदा आरब्धः तदा काव्यस्य अधिक्षेपः अथवा उपेक्षा काव्यानां पुराणानां तत्र निष्प्रयोजकं तत् औट्डेटेड् इति बुद्धिप्रक्षालनं मैण्ड् वाश् कुर्वद्भिः वैदेशिकैः
इतिहासरचनाक्रमः कश्चित् अन्यथा उत्पादितः अस्माकं मनसि स एव उचितः क्रमः इति तैः चितः। वस्तुतः भ्रममूलकः एव अयं विषयः, इयं परम्परा। अतः अत्र किं जातम्, इदानीं तत् केवलं ऐतिहासिकविषयज्ञानपर्यन्तमेव इतिहासग्रन्थः तैः येन क्रमेण विरचितः, सः केवलम् इतिहासज्ञानं सम्पादयति, इतिहासज्ञानसम्पादकः सः। भारतीयः इतिहासरचनामार्गः कः इत्युक्ते काव्यमार्गः, पुराणमार्गः। तत्र केवलं डाटा कलेक्शन् नास्ति, इन्फार्मेशन् स्वीकृत्य तदुपरि आत्मनः परिष्कारः, संस्कारः कथं जायेत। अतः केवलम् अमुकवर्षे अयमुत्पन्नः राजा एतानि वर्षाणि जीवितवान्, पुनः एकस्मिन् दिने मृतः इति वर्षकथनमात्रेण, तज्जीवितकाले तेन आचरितानां केषाञ्चन कार्याणाम् उल्लेखमात्रेण इतिहासः न भवति। इतिहासपठनेन यः पाठकः अस्ति, यः अधीति अस्ति, सः संस्कारवान् भवेत्। अतः रामायणादीनि यानि काव्यानि सन्ति ऐतिहासिकान्येव। तत्र सुपुरुषचरितम् इति कथनेन केवलं चरितम् इति पदस्य, चरित्रम् इति पदस्य हिस्टरी इति नार्थः, आचारः इत्यर्थः, चारित्र्यम्, आचारः उपदिष्टः अस्ति। अतः आचारयुक्त इतिहासतत्त्व अवलोकनेन, अध्ययनेन पुरुषः आचारवान् भवति, संस्कारवान् भवति। इदं महदुद्देश्यं मनसि निधाय प्रवर्तितः काव्यमार्गः। तस्मात् कारणादेव भारतीय इतिहास अवगमनाय काव्यमार्गः अवश्यम् अवलम्बनीयः, काव्यानि अनुसन्धेयानि भवन्ति। तस्मात् कारणात् इयं गोष्ठी अत्र सम्प्रवर्तिता। अस्माकं संगोष्ठ्याः उद्घाटकत्वेन आगताः सन्ति आचार्याः तिरुमलाचार्य कुलकर्णिवर्याः। इमे आचार्याः पूर्णप्रज्ञा विद्यापीठे बेङ्गळूरु नगरस्थे अलङ्कारशास्त्रविभागस्य आचार्याः, अध्यक्षाः सन्ति। एतेषाम् आचार्याणां परिचयः बहूनां तु वर्तते, बहूनां न वा वर्तेत। आचार्याणाम् अस्ति 20 कार्यानुभवः। आचार्याः रसाभासमपि जानन्ति, हेत्वाभासमपि जानन्ति। न्यायविदः आचार्याः, न्यायवासना आचार्याणां रुचिम् आदधानाः साहित्यशास्त्रे, साहित्यविद्यां, काव्यं काव्यशास्त्रम् एतत् अधीत्य सम्प्रति छात्रान्, शिष्यान् अध्यापयन्तः वर्तन्ते आचार्याः। विद्यावारिधयः भवन्ति। नाना स्थानेषु विद्वद्भिः, विशिष्टसंस्थाभिः, विशिष्य पलिमारु मठद्वारा, पण्डार्केरी मठद्वारा आचार्याः पुरस्कृताः सन्ति। बिरुदावली एव भवति आचार्याणां। बिरुदावली विराजमानानाम् इति उच्यते खलु। आचार्याणां स्थाने इयं बिरुदावली भवति। प्रवचनाचार्याः इमे भवन्ति, प्रवचनकुशलाश्च भवन्ति, किन्तु तथ्यं कथयन्ति। व्यामिश्रेणेव वाक्येन बुद्धिं सम्मोहयति इति पक्षः आचार्याणां नास्ति। अहम् उडुपी महाविद्यालये अन्यत्र च आचार्याणां व्याख्यानानि श्रुतवान्। यूट्यूब् मध्येपि व्याख्यानानि लभ्यन्ते। यथार्थं कथयन्ति, तथ्यं कथयन्ति। निरूपणशैली अत्यन्तं हृद्या भवति। यतोहि न्यायशास्त्रमर्मज्ञाः इति कृत्वा तत्र सप्रमाणकथने कुशलाः भवन्ति। काव्यमार्गमपि जानन्ति इति कृत्वा मनोहरमपि वक्तुं शक्नुवन्ति। हितं मनोहरञ्च वक्तुम् इमे समर्थाः इति
बहोः कालात् आमिमन्त्रयिषा आसीत् आचार्याणाम् अत्र परिसरे। अयं उचितः कालः, सः मुहूर्तः सम्प्रति समागतः इति कृत्वा आचार्याणां तिरुमलकुलकर्णी महाभागानां कृते परिसरपक्षतः विद्याशाखापक्षतः हार्दं हार्दं भूयो भूयः स्वागतवचांसि अहम् अर्पयामि, कथयामि, स्वागतं व्याहरामि। अहं निदेशकान् निवेदये पुष्पगुच्छं प्रदाय स्वागतं व्याहरन्तु इति। एतादृशगोष्ठीनां मार्गदर्शकाः भवन्ति निदेशकाः। हंसधर झा आचार्याः शृङ्गेरीं प्रति विहारस्य महान् सम्बन्धः वर्तते। एतस्य क्षेत्रस्य प्रथमे आचार्याः सुरेश्वराचार्याः। मिथिलायाः ते आचार्याः अपि तस्मात् एव देशात् तत्र समागताः। अतः अयं विशिष्टः कश्चन सम्बन्धः आकस्मिकः इति आचार्याः चिन्तयन्तः अपि अत्र अस्ति किञ्चित् काचित् दैविकी प्रेरणा इत्येव अस्माकं मनसि भाति। कलाकार बहुत लोग होते हैं, लेकिन कतरदान होने के संभावना बहुत कम होती है। आचार्य झा जी इतने सरल और सज्जन और सहृदय हैं, एक भी उनके मुंह से जोर से आवाज अब तक मैं नहीं सुना। इतने सरल हैं आचार्य, दैवज्ञ हैं। एते कार्तान्तिकाः, ज्योतिर्विदः, ज्योतिषशास्त्रस्य काव्यशास्त्रस्य च महान् सम्बन्धः वर्तते। भवन्तः नवग्रहान् चिन्तयन्ति, वयं नवरसान् चिन्तयामः। भवन्तः भावान् चिन्तयन्ति, भूयो किं होरादयस्तनुकुटुम्ब सहोत्त इति लग्नभावः द्वितीयभावः इति भावान् चिन्तयन्ति। वयमपि भावचिन्तकाः, निर्वेदग्लानिशङ्काद्याः कल्पयामः। वयं भावान् परिशील्य महापुरुषाणां स्वभावं विज्ञाय काव्यमार्गे प्रवर्तेमहि। अतः भावचिन्तकाः। मेलापके भवन्तः गुणचिन्तकाः भवन्ति, वयमपि गुणचिन्तकाः, काव्यगुणान् चिन्तयामः। विशेषतः पश्यामः अत्र अस्ति महान् सम्बन्धः। भवन्तः कूटान् पश्यन्ति मेलापके, तत्र सर्वत्र चन्द्रः एव प्रधानं। सर्वेषु कूटेषु गणेषु चन्द्रः एव प्रधानः भवति। चन्द्रं प्रधानं कृत्वा भवन्तः गुणकथनं कुर्वन्ति। अनयोः युगलं नाम योगः सुयोगः भवति, दाम्पत्यं सुस्थिरं भवति न भवति इत्यादि चिन्तयन्ति। वयमपि चन्द्रसम्बन्धिनमेव विचारं कुर्मः। विशिष्य शृङ्गारप्रधाने दाम्पत्योपदेशः क्रियते काव्येषु। चन्द्रमुखी इति आरभ्यते, चन्द्रवन्मुखम् इति आरभ्यते, पुमालङ्कारेण आरम्भः क्रियते चेदपि काव्यस्य कवेः तन्निर्मातुः मुख्यम् उद्देश्यं भवति तत्र दाम्पत्योपदेशः। सुखदाम्पत्योपदेशः एव तस्य काव्यस्य शाकुन्तलादेः मुख्यम् उद्देश्यं भवति। तादृश दाम्पत्य सिद्धिः सम्पादनीया चेत् चन्द्रः एव। भवन्तः अपि वदन्ति यस्यां मनः समासक्तं तामेव विवहेत् बुधः इति। अन्ततो गत्वा भवन्तः कूटपरिशीलनं कृत्वा यस्यां मनः समासक्तं तामेव विवहेत् बुधः इति उपदिशन्ति। वयमपि काव्यमार्गे एतादृशमेव उपदिशामः। रामादेः चरित्रं दुष्यन्तादेः चरित्रं यदि परिशीलयामः, अत्यन्तं तयोः साङ्गत्यं सामीप्यं दाम्पत्यं परिशीलयामः। अतः आवयोः महान् सम्बन्धः काव्यशास्त्रस्य
ज्योतिषशास्त्रस्य च महान् सम्बन्धः अस्ति। अतः स्थाने भवताम् आध्यक्ष्यम् इति वयं चिन्तयन्तः भूयो भूयः स्वागतवचांसि व्याहरामः। आचार्येभ्यः हंसधर झावर्येभ्यः स्वागतं स्वागतं स्वागतम्। चित्रमागतं वा? एतस्मिन् कार्यक्रमे अभ्यागतत्वेन आगताः आचार्याः राधायस् वर्याः, एतस्य परिसरस्य पूर्वप्राचार्याः, साहित्यविभागे कार्यमपि कृतवत्यः, हृद्यया अनवद्यया शैल्या शास्त्रं काव्यशास्त्रं पाठयन्त्यः शिष्याणां मेधाम् अभिवृद्धन् तादृश्यः इमाः आचार्याः राधावर्याः समागताः। राधा भवति चेत् कृष्णोऽपि भवेदेव, नारायणः साक्षात्। अतः सपत्नीका नाम सपतिकाः इमाः आगताः सबान्धवाः, ताः अपि वयं वचसा स्वागतेन तोषयामः। अन्येपि सूर्यहेब्बारः समाहूतः समागतो वर्तते। एतस्य परिसरस्य पूर्वछात्रः, प्रतिभावान् छात्रः। अन्ये च अत्र समवेताः सन्ति प्रतिभागिनः, अन्यविभागीयाः छात्राः, अस्मद्विभागीयाः प्रेयांसः छात्राः, विद्याशाखीयाः अध्यापकाः, संयोजकाः, कोम्पेल्लिवर्याः आगताः। आगतानां सर्वेषां कृते स्वागतं व्याहरामि। राधावर्याभ्यः पुष्पगुच्छं प्रदाय स्वागतं व्याहर्तुम् अहं निवेदयामि अस्मन् निदेशकान्। चित्रकाव्यमपि अन्यतमम्। अस्तु, सर्वेभ्यः पुनरेकवारं स्वागतं, धन्यवादः। साहित्यविद्याशाखायाः समन्वयकाः वर्तन्ते, अत्यन्तसरसतया भाषन्ते। अस्माकं गुरवः वर्तन्ते आचार्याः राघवेन्द्रभट्टाः। प्रत्येकस्मिन् पदे सङ्गोष्ठ्याः सफलतायै बहु मार्गदर्शनं कृतवन्तः। प्रत्येकस्मिन् पदे सूचनां दत्वा उपकृतवन्तः सन्ति। अतः सभामुखेन तेषां कृते अहमेव पुष्पाणि दत्वा स्वागतं व्याहरामि। इदानीं कुञ्जिकाभाषणं करिष्यन्ति आचार्याः तिरुमल पि कुलकर्णी आचार्याः। अहं सूचयामि वा अग्रे गन्तुम्?
श्रीगुरुभ्यो नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। अस्यां सभायां समुपस्थितान् अध्यक्षवर्यान् एवं अन्यान् विदुषश्च संप्रणम्य एवं प्रियान् छात्रान् अभिनन्द्य किञ्चित् प्रस्तोतुम् इच्छामि। तत्र छात्राणां मध्ये उपवेशनम् अध्यापकानां कृते अत्यन्तं प्रियकरं कार्यं भवति। तस्य अवकाशः अत्र भिन्नया रीत्या लब्धः इति मम मनः प्रसन्नं भवति। इदानीं विषयप्रवेशः क्रियते। मम एकं सौभाग्यमासीत् 25 वर्षेभ्यः प्राक् अद्य इदानीं ये कुलपतिमहोदयाः सन्ति श्रीनिवासवर्खेडि महोदयाः, तैः सह अहं हैदराबाद् नगरे वर्षद्वयं यावत् संस्कृतसङ्गणकसम्बन्धे ट्रैनिङ्ग् लब्धवान्। ततः आरभ्य एतावत्पर्यन्तं सङ्गणकस्य सम्बन्धः वर्तते। अहम् अत्र किञ्चित् सङ्गणके प्रदर्शयन् वदामि, अनन्तरम् अन्ते किञ्चित् प्रदर्शयामि तत्रैव। तत्र प्रथमतः विषयः वर्तते संस्कृतकाव्यानि एवं साम्प्रतिकसामाजिकसमाज उपयोगः इति। तत्र अस्माकं काव्यमीमांसाकाराः सर्वे काव्यस्य प्रयोजनानि कानि इति विषये बहु उक्तवन्तः सन्ति। तस्य प्रथमतः कश्चन सङ्ग्रहः क्रियते। तत्र अनुबन्धचतुष्टयस्य ज्ञानं सर्वेषाम् आवश्यकम् इति वयं जानीमः एव। तत्र काव्यानां प्रयोजनानि कानि सन्ति इति यदि बहूनां ग्रन्थकाराणां विषयः सङ्गृह्यते, अग्रे कुर्वन्तु। तत्र षड्विधानि प्रयोजनानि सङ्गृहीतानि सन्ति। तत्र अग्रे किञ्चित् उपरि गच्छतु। तत्र विवरणमपि अधः तावत् तदपि दृश्यताम्। उपरि तन् सङ्ग्रहः अपि दृश्यते। तत्र तत्सम्बद्धानि वाक्यानि अग्रे सन्ति। यदि वयं पश्यामः तत्र आनन्दः तस्य अन्ये शब्दाः अन्यान्यग्रन्थकारैः उल्लिखिताः सद्यः परनिर्वृतिः, परमाह्लादः, प्रीतिः, स्वान्तः सुखं। पश्यन्तु कीदृशानि प्रयोजनानि सन्ति। अन्ततो गत्वा पुरुषस्य किं प्रयोजनं? स्वान्तः सुखं। भारतीयचिन्तना एवं वर्तते, सुखं न बहिस्तः आगच्छति किन्तु अन्ततः अभिव्यज्यते इति। यदि इयं दृष्टिः अस्माभिः प्राप्यते तर्हि समस्तं जगत् मङ्गलमयं भवति, सुखमयं भवति। अतः काव्यस्य प्रधानप्रयोजनं भवति स्वान्तः सुखं, सद्यः परनिर्वृतिः इति। तत्र विनोदः इति शब्दः नाट्यशास्त्रकारेण भरतेन उक्तः अस्ति। तत्र न केवलं स्वान्तः सुखं, कदाचित् विश्रामः अपेक्षते, मनोरञ्जनम् अपेक्षते, न परम आनन्दः तत्र अपेक्षितः काव्यस्य। काव्यस्य इदानीम् अवकाशः वर्तते, अद्यतनचलच्चित्राणि, धारावाहिकाः इत्यादि। तत्र कुतः वयं तत्सर्वं पश्यामः? केवलं मनोरञ्जनार्थमपि कदाचित् पश्यामः। एवम् आनन्दः विनोदः इति। कीर्तिः व्यवहारः। तत्र कर्नाटकदेशे अण्णावरु इति कथ्यते राजकुमार, एकः BL वेणु इति, सः एकत्र लिखितवान्, अहम् अनाथः,
जीवने कथं वर्तितव्यम् इति अहं राजकुमार चलच्चित्रस्य दर्शनेनैव ज्ञातवान् इति। पिता कथं भवेत्, माता कथं भवेत्, भ्राता कथं भवेत्, अग्रे अहं जीवने यद्यत् लब्धवान् तत्सर्वं चलच्चित्रेणैव लब्धवान् इति। एवं व्यवहारः भवति। पुरुषार्थानां धर्म अर्थ काम मोक्ष रूप पुरुषार्थप्राप्तिः, उपदेशः, कृत्याकृत्यविवेकः, विधिनिषेधमयः धर्माधर्मव्युत्पत्तिः, मया धर्माधर्मव्युत्पत्तिः काव्येन भवति। एवम् अमङ्गलनाशः, शिवेतरक्षतये इति तस्य संग्रहः कृतः वर्तते। एवं एतानि प्रयोजनानि भवन्ति। एतानि प्रयोजनानि तत्र अग्रे गच्छन्तु। भिन्नभिन्नजनैः कथितः वर्तते। तत्र तुलसीदासः इति एकः कविः स्वान्तस्सुखाय तुलसी रघुनाथगाथाम् इति वदति। मन्दः कवियशः प्रार्थी इति कालिदासः रघुवंशे वदति अग्रे। तत्र वस्तुतः सर्वाणि प्रयोजनानि एकेन न उक्तानि, अन्यान्येन भिन्नं भिन्नं उक्तं, भिन्न भिन्न शब्देन उक्तं। तत्र भरतः विनोदजननम् इति विनोदशब्दं तत्र प्रयुङ्क्ते। धर्म्यम् अर्थ्यं यशस्यं सोपदेश्यम् इति वदति। मम्मटः वस्तुतः बहूनि प्रयोजनानि एकत्र सङ्कलीकृत्य उक्तवान् अस्ति। अत्यन्तं प्रसिद्धः अयं श्लोकः वर्तते, काव्यं यशसे अर्थकृते। अहं तद्विषये अधिकं न वदामि, अग्रे गच्छन्तु। तत्र एकं स्वारस्यं, GSR कृष्णमूर्तिमहोदयः एकस्मिन् लेखने इदं वदति, तस्य उल्लेखः अन्ते मया कृतः वर्तते। तत्र कीर्तिः धनं केवलं कवेः प्रयोजनं, व्यवहारः उपदेशः केवलं सहृदयस्य, आनन्दः अमङ्गलनाशः एवम् अन्ये पुरुषार्थाः, सर्वे पुरुषार्थाः ते उभयोः भवन्ति। यतः कविः तत्र एकत्र ध्वन्यालोचनस्य व्याख्याने अभिनवगुप्तः वदति, कविः लिखन् लिखन् श्लोकं रचयन् स्वयम् आश्चर्यम् अनुभवति, मया एवं रचितं वा इति। तस्य मनसि पूर्वम् एवं न भवति, तादृशं कश्चन अनुभवः तेन प्राप्यते। अतः पुरुषार्थलाभः कवेः अपि बहुधा अस्ति इति वक्तुं शक्यते। तत्र नाट्यशास्त्रे यागतिर्वेदविदुषां, यागतिर्यज्ञवेदिनां, यागतिर्दानशीलानां तां गतिं प्राप्नुयात् सः इति रूपेण संग्रहरूपेण वक्तव्यं चेत् काव्येन किं न लभ्यते इति। तत्र साहित्यदर्पणे उक्तः एव विषयः, किञ्चित् सारल्येन मनोहररूपेण उक्तं। चतुर्वर्गफलप्राप्तिः भवति, सुखात् भवति, अल्पधियामपि भवति, काव्यात् भवति इति। काव्यस्य प्रयोजनं एतदपेक्षया अत्यन्तं सरलतया वक्तुं न शक्यते। अत्यन्तं परिणामकारी चित्रणमिदं भवति। सुखात् भवति, अल्पधियामपि भवति। इदम् अत्यन्तं सारभूतं वर्तते। अग्रे गच्छामश्चेत् धर्मार्थकाममोक्षेषु वैलक्षण्यं, कलासु च वैलक्षण्यं, प्रीतिं करोति, कीर्तिं करोति। अग्रे शीघ्रं गच्छामः। एतेषां सर्वेषां सङ्ग्रहः एव अत्र कृतः वर्तते। अग्रे गच्छामः। भामः उक्तवान्, जगन्नाथः एकम् उक्तवान्, वस्तुतः 6 प्रयोजनानि इति वदामः, वस्तुतः 7मं स्थानमपि दातव्यं वा इति। कीर्ति परमाह्लाद गुरुराजदेवता प्रसादादि अनेक प्रयोजनकम् इति। प्रसादस्यापि स्थानं, केवलं जगन्नाथस्य वचने प्रसादस्य स्थानमागतमस्ति। अन्यत्र कुत्रापि प्रसादस्य उल्लेखः अधिकतया न कृतः अस्ति, परन्तु पुरुषार्थप्राप्तौ प्रसादः कुत्रापि अन्तर्भवति इति अन्येषाम् आशयः इति वक्तुं शक्यते। विभागकथनावसरे तत्र यथा कथञ्चित् विवक्षानुसारेण भिन्नं भिन्नं क्रमम् अनुसरन्ति कवयः, चिन्तकाः इति पश्यामः। इदं सर्वं GSR कृष्णमूर्तिमहोदयेन एकस्मिन् लेखने यत् सङ्गृहीतं वर्तते, तस्यैव अत्र प्रस्तुतीकरणं कृतं वर्तते। तत्र काव्यस्य इदं मुख्यं प्रयोजनं वर्तते, शास्त्रेषु यत् कठिनतया उक्तं, यस्य बोधः काठिन्येन जायते, तस्य प्रयोजनं, तस्य बोधः अत्यन्तं सुलभतया भवति। तेन किं भवति, अधनस्येव दातृत्वं, क्लीबस्येव अस्त्रकौशलम्, अज्ञस्येव प्रगल्भत्वम्, अकवे शास्त्रवेदनम् इति
इदं सुभाषितं ज्ञापयति सङ्गीतसाहित्यकलाविहीनः साक्षात् पशुः पुच्छविषाणविहीनः। एवञ्च एकेन वाक्येन वक्तव्यं चेत् काव्यानां प्रयोजनं न केवलं साम्प्रतिकसमाजस्य सर्वकालेष्वपि किमस्ति इति चेत् पशुत्वात् मानवं मनुष्यत्वं प्रति आनयति काव्यम्। अन्येषु शास्त्रेषु बह्वपि भवतु पाण्डित्यं, परन्तु साहित्यसम्बन्धः न भवति चेत् तत्रापि अहं वदामि बहवः केवलं काव्यानाम् अध्ययनं कुर्वन्ति, काव्यमीमांसायाः अध्ययनं न कुर्वन्ति। काव्यमीमांसकेषु भावानां सम्पर्कः वर्तते। मम बहुषु सन्दर्भेषु वेदना भवति। संस्कृतज्ञाः प्रायः 10,000 काव्यानाम् अध्ययनं कुर्वन्ति, काव्यानां पाठनं कुर्वन्ति, परन्तु रसस्य भावस्य कः भेदः इति न जानन्ति। भावसन्धिः, भावशबलता इत्यादीनां परिचयः एव न भवति। तेषां परिचयः भवति चेत् एकः विलक्षणः संस्कारः मनसः भवति। तेन दातृत्वं भवति, प्रगल्भत्वं भवति, नैपुण्यं भवति, तत्सर्वं भवति। एवम् अत्र अनन्तरं भवन्तः द्रष्टुं शक्नुवन्ति। यतः अग्रे बहवः विषयाः। कटुक औषधवत् शास्त्रम् अविद्याव्याधिनाशनं वक्रोक्तिजीविते कुन्तकेन उच्यते। आह्लादामृतवत् काव्यम् अविवेकगतापहम्। विवेकः सम्पाद्यते काव्येन। अतः शास्त्राण्यपि अध्येतव्यानि, काव्यमपि अध्येतव्यम् इति एतावत्पर्यन्तस्य भागस्य एकः सारः वर्तते। अग्रे वयं पश्यामश्चेत् साम्प्रतिकसमाज उपयोगः इत्यस्मिन् सन्दर्भे द्रष्टव्यं चेत् कश्चन वीसी इति प्रसिद्धः, सर्वत्र प्रसिद्धः नास्ति, विनीत चैतन्यमहोदयः इति। सः हैदराबाद् नगरे अस्ति। चिन्मया मिशन् ब्रह्मचारी अस्ति सः इदं वदति, फैक्ट्री वर्सेस् म्यूजियम वर्सेस् फैक्ट्री इति। किञ्चित् अधः करोतु। सः वदति अस्माकम् अधः तत्र वस्तुसङ्ग्रहालये प्राचीनानि वस्तूनि संरक्ष्यन्ते। तस्य उद्देश्यमेव वस्तुसङ्ग्रहः, वस्तूनां दर्शनेन, प्राचीनवस्तूनां दर्शनेन जनानाम् आनन्दः। इदानीं साम्प्रतिक संस्कृतगुरुकुलानि वस्तुप्रदर्शनानि तु भवन्त्येव। प्रायः सर्वस्य समाजस्य भावना एवमस्ति, वेदादिशास्त्राणि अत्यन्तं मान्यानि सन्ति, तेषां संरक्षणं गुरुकुलेषु क्रियते, मठेषु क्रियते इति। अन्या एका दृष्टिः वर्तते फैक्ट्री मध्ये प्राचीनवस्तूनां दर्शनं न भवति, किन्तु इदानीं यस्य उपयोगः वर्तते तस्य आविष्कारः भवति, तस्य निर्माणं भवति। इदानीं करोना सन्दर्भे झटिति बहूनां मुखाच्छादनानाम् आवश्यकता जाता। तदा फैक्ट्री मध्ये तेषाम् उत्पादनं क्रियते। एवञ्च सम्प्रति यस्य उपयोगः तस्य उत्पादनं फैक्ट्री कार्यागारस्य तस्य लक्ष्यं भवति। इदानीं संस्कृतज्ञानां दृष्टिः तत्र म्यूजियम दृष्टिः भवेद्वा फैक्ट्री दृष्टिः भवेद्वा इति विनीतचैतन्यमहोदयः पृच्छति। दृष्टिसृष्टिः इति एकं वाक्यं वर्तते। यादृशी दृष्टिः भवति तादृशी सृष्टिः भवितुमर्हति। वयं कथं चिन्तयामः तदनुगुणं वर्तामहे, अस्माकं क्रियाः भवन्ति। अतः दृष्टौ एवं भवति चेत् यत्किमपि शास्त्रं भवतु तत्र आधुनिकसमाजस्य, अहम् अभिनन्दामि ये एतां शीर्षिकां दत्तवन्तः, साम्प्रतिकसमाज उपयोगः सर्वत्रापि शास्त्रे चिन्तनीयः वर्तते। अतः साम्प्रतिकसमाज उपयोगः इति भावना भवेत् चेत् वयं फैक्ट्रीवत् दृष्टिं स्थापयामः इति। तत् इदानीं कः उपयोगः, इदानीं किं करणीयम्, इदानीम् अनया दृष्ट्या अस्माभिः अग्रे गम्यते चेत् तत्र तदेव भवतु। तत्र साम्प्रतिकसमाजस्य लक्षणं किं वर्तते। इदानीं जनानां यथा पूर्वं केवलं भावना प्रकर्षः आसीत् अथवा मौलिकता मौल्यप्राधान्यमासीत्, तथा नास्ति। इदानीं जनाः तार्किकाः जाताः। ते सर्वे लाजिकल थिंकिंग तत्र अभिरुचिं रक्षन्ति, कुतूहलप्राधान्येन गच्छन्ति, इन्फॉर्मेशन प्रेजेंटेशन
इदानीम् इदमेव अहम् अन्यत्र गत्वा यत्र कुत्रापि केवलं भाषणं करोमि चेत् न कोऽपि दशनिमेषाधिकं शृणोति। तत्र प्रेसेण्टेशन् किञ्चित् भवति चेत् अहमपि केवलम् अत्यन्तं सरलरूपेण अत्र प्रदर्शनं कृतवान्। केचन छात्राः आधुनिकाः भवन्ति, अत्यन्तं सौन्दर्येण तस्य प्रस्तुतीकरणं कुर्वन्ति। एवं प्रेसेण्टेशन् अपेक्षते। तत्रापि केवलं प्रेसेण्टेशन् एव न भवेत्, अन्तः सत्त्वमपि भवेत्, बहिरेव मनोहराः इति न भवेत्। एवम् अस्माकं शास्त्रे यत् सत्त्वं वर्तते तत्र कौतूहलं योजयित्वा, इन्फार्मेशन् योजयित्वा, तार्किकतां योजयित्वा, यथा आधुनिकजनानाम् अभिरुचिः वर्ध्येत तथा तस्य प्रस्तुतीकरणे अस्माकं दृष्टिः भवति चेत् तदा शास्त्राणां मौलिकता इतोपि अभिवृद्धा भवति। तदर्थम् अस्माभिः किं करणीयमिति अहं चिन्तयामि। मम अनुभवानुसारेण तत्र टार्गेटेड् ऑडियन्स् इति कथ्यते। आधुनिक साम्प्रतिकसमाजः इत्युक्ते तत्र बहवः भागाः सन्ति। तत्र छात्राः सन्ति, अध्यापकाः सन्ति, सामान्यजनाः सन्ति, अन्यान्यशास्त्रेषु संशोधकाः सन्ति। पश्यन्तु, इदानीम् IIT, ऐसर् इत्यादि स्थलेषु, नाना विश्वविद्यालयेषु, नानाक्षेत्रेषु कार्यं कुर्वन्तः संस्कृतप्रेमिणः बहवः जनाः सन्ति। तेषाम् एक्सेस् नास्ति। इदानीं यः कश्चन नगरनिर्माणविषये PhD करोति अथवा तत्र कौशलं वर्तते, पाठं करोति, सिटी इन्फार्मेशन् इत्यादि, तस्य नगरविषये संस्कृतकाव्येषु किम् अस्ति इति कुत्र द्रष्टव्यं कुत्रापि न लभ्यते। नास्ति वा? रामायणे अयोध्यानगरस्य विषये वर्तते, किष्किन्धानगरस्य विषये वर्तते, लङ्कानगरस्य विषये वर्तते। वयं न जानीमः कुत्र कुत्र पुराणेषु कुत्र कुत्र नगरस्य विषयाः के वर्णिताः सन्ति। संस्कृतस्य काव्यमित्युक्ते पुराणसाहित्यं सर्वम् आगच्छति खलु। तत्र यत्र कुत्र किं किं वर्तते, विशेषतः ह्युम्यानिटीस्, इदानीं सैकालजि जनाः सन्ति, तेषां कृते रामायणमहाभारतादौ दाम्पत्यविषये किमुक्तं, स्त्रीस्वातन्त्र्यविषये किमुक्तम्, अथवा कुटुम्बविषये किमुक्तं, ते वस्तुतः उल्लिखितुम् इच्छन्ति। तेषाम् अभिरुचिः वर्तते, परन्तु तदनुगुणतया अस्माकं सविधे किं वर्तते तेषां दातुम्। अतः टार्गेटेड् ऑडियन्स् इति ये वर्तन्ते, लक्ष्ये, तत्र जनेषु लक्ष्यानुसारेण भिन्नं भिन्नं कृत्वा तेषां कृते अस्माभिः किञ्चित् सज्जीक्रियते चेत् तदा सर्वेषाम् अत्र दृष्टिः भवति। मम कथनस्य सारः अयं वर्तते, किं प्रयोजनं वर्तते इति कथितं वर्तते, तत् प्रयोजनं सार्वकालिकं वर्तते। सार्वकालिकविषयाः संस्कृतसाहित्ये सन्ति, तेषां प्रस्तुतीकरणे अस्माभिः दृष्टिः दातव्या वर्तते। यतः भरतेन काव्यमहिमा एवम् उक्तः वर्तते। अग्रे गच्छन्तु। अत्यन्तं हृदयङ्गमरूपतया सः एवं भरतनाट्यस्य प्रथम अध्याये कथयति, त्रेतायुगे धर्मह्रासः यदा जातः महेन्द्रप्रमुखाः देवाः ब्रह्माणम् अपृच्छन्, तदा पितामहः नाट्यशास्त्रं विरच्य भरतमादिष्टवान् अस्य प्रयोगं करोतु इति। तत्र क्रीडनीयकमिच्छामः इति, यथा जनाः क्रीडन्तः धर्मे न्यायमार्गे गच्छेयुः तथा इति। तत्र किं किं वर्तते, क्वचित् धर्मः, क्वचित् क्रीडा, क्वचित् अर्थः, क्वचित् शमः, क्वचित् हास्यं, क्वचित् युद्धं, क्वचित् कामः, क्वचित् वधः। एवं धर्मो धर्मप्रवृत्तानां, कामः कामोपसेविनां, निग्रहो दुर्विनीतानां, विनीतानां दमक्रिया। कः महिमा? एतावान् महिमा, एतावानस्य महिमा इति यथा कथ्यते, एतावान् महिमा कस्य शास्त्रस्य वर्तते? सर्वमत्र वर्तते। अग्रे अनन्तरं पठन्तु, अग्रे किञ्चित् गच्छामः। अग्रे दुःखार्तानां, शमार्तानां, शोकार्तानां तपस्विनां विश्रान्तिजननं काले। अन्ते कथ्यते तेन, न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला। तत्रैव नासौ योगः न तत्कर्म नाट्येऽस्मिन् यन्न दृश्यते इति। सर्वमपि काव्ये आनेतुं शक्यते, वर्तते। तस्य इदानीं
अयं प्रश्नः सर्वेषाम् अस्माकं संस्कृतज्ञानां किं वयम् एतेषाम् अंशानां साक्षात्कृतीकरणे समर्थाः। यद् वर्तते संस्कृतस्य कृते प्रतिवर्षं सर्वकारेण शतकोट्यधिकरूप्यकाणि दीयन्ते। वयं ट्याक्स् कर धनं वर्तते, सर्वेषां सामान्यजनानां धनं तद्वर्तते। किं वयं सामान्यजनानां कृते संस्कृते यः निधिः वर्तते तस्य दाने समर्थाः, तावत्पर्यन्तं वयं गन्तुं शक्नुमः वा इति। तदर्थं किं करणीयं? साम्प्रतिक उपयोगस्तु वर्तते। तत् यथा मया उक्तं, प्रथमतः संस्कृतछात्रान् यदि लक्ष्यीकृत्य किमपि कर्तुम् उद्युक्ताः भवामः, इदानीं प्रायः सर्वे लिखन्ति, संस्कृते प्रबन्धं लिखन्ति, शाला छात्राः अपि लिखन्ति। यदि तेषां कृते वयं पञ्चषाणाम् अलङ्काराणां बोधनं कृत्वा केवलम् अर्धघण्टाभ्यन्तरे बोधयितुं शक्यते। एकवारं लिखन्तु किञ्चित्, अनन्तरम् अलङ्कारान् उपयुज्य लिखन्तु इति वदामश्चेत्, एकः प्रयोगः अयं कृतः। एकः एवं लिखितवान्, प्रथमतः भारतदेशः बहु प्राचीनः, देवानाम् आवासः हिमालयः अत्र वर्तते, नदीषु श्रेष्ठा गङ्गा अत्र प्रवहति इति लिखितवान्। अनन्तरम् अलङ्काराणां बोधनानन्तरं सः एवं लिखितवान्, तत्रैव भारतस्य इतिहासः प्राचीनः इति वर्तते खलु, तत्र सः अलङ्कारं योजितवान्। भारतस्य इतिहासः हनुमतः बालः इव वर्धते एव, यावत् प्राचीनं गच्छामः तावत् तत् प्राचीनं गच्छति। एवं तत्रैव गगनचुम्बी गिरिसमूहः हिमालयः, यः देवानामप्यालयः, तत्र आलयः इति शब्दस्य प्रासः जातः। अस्य देशस्य किरीट इव शोभते, केवलं हिमालयः अत्र वर्तते इति उक्तमासीत्, इदानीं हिमालयः सः किरीट इव वर्तते, आकारेण साम्यं जातं, तत्र प्रयोगः जातः। गङ्गा अस्ति, सा गङ्गा त्रिमूर्तिसम्बन्धिनी गङ्गा इति, एवं प्रतिवाक्यं तत्र परिष्कारः भवति। अहं प्रतिवर्षम् अस्माकं संस्कृतछात्राणां प्रश्नपत्रिकाः, उत्तरपत्रिकाः परिशीलयामि। तत्र क्रमेण ह्रासः जातः अस्ति। वस्तुतः अभिवृद्धिः सम्पादनीया। इदानीम् इंजिनियरिङ्ग् MBBS इत्यादि मध्ये सर्वत्र इति तत्रापि न वदामि, तत्रापि ह्रासः वर्तते, परन्तु अत्यन्तं श्रेष्ठाः काश्चन कलाशालाः सन्ति। ऐसर् इत्यादि स्थलेषु अत्यधिक प्रयोगाः, तत्र समग्र कलाशालायां ये पठन्ति ते सर्वे विज्ञानिनः एव। तादृशस्थित्या अत्र ये वदन्ति, ये अत्र आगच्छन्ति ते सर्वे लिखन्ति इति यत्र कुत्रापि न दृष्टं। तत्र शतपत्रिकाणाम् अवलोकनं क्रियते चेत् 5 पत्राणि एव अत्यन्तम् उन्नतस्तरे भवन्ति। वस्तुतः तां स्थितिं नेतुं, तां स्थितिं गन्तुम् अधिकः क्लेशः नास्ति अस्माकं छात्राणाम्। एवं मम कथनस्य आशयः वर्तते, केवल साम्प्रतिकसमाज उपयोगः इत्यत्र चैरिटी बिगिन्स् फ्रम् होम् इति रीत्या प्रथमतः संस्कृतछात्राणाम् अभिवृद्धिः यथा स्यात् काव्यांशानां स्वीकृत्य एवं कर्तुं शक्यते। एवं छन्दसां बोधनं, पद्यरचना कार्यशाला इति धनञ्जय महोदय, अत्र सूर्य हेब्बार महोदय अपि तत्र भागं स्वीकृतवान्। करोना काले तत्र आन्लैन् मध्ये पद्यरचना कार्यशाला इति आयोजिता। तत्र अमेरिका, सिङ्गपूर् इत्यादि बहुभ्यः देशेभ्यः तत्र आगत्य 7 दिनपर्यन्तं 10 दिनपर्यन्तं तत्र कार्यशाला सा आयोजिता। तत्र बहवः कथं पद्यानि रचनीयानि इति ज्ञातवन्तः। अहं स्वयमपि अनुभूतवान्। बहूनां छात्राणां मुखेपि पश्यामि, यदा ते प्रथमं श्लोकं कुर्वन्ति महान्तम् आनन्दम् अनुभवन्ति। काव्यस्य रचने तत्र रसः मा भवतु, भावाः मा भवन्तु, अलङ्काराः मा भवन्तु, केवलं जीवने प्रथमवारम् अत्र कति जनाः श्लोकान् रचितवन्तः? हस्तमुत्तोलयन्तु। नूतनं तत्र प्रयत्नः करणीयः। तत्र श्लोकाः यदा रच्यन्ते तदा कवित्वं वा भवतु, तत्र कालिदासस्य आवल्यां तस्य पङ्क्तौ स्थानं लभ्यते खलु।
अनन्तरं क्रमेण तस्य परिवर्तनं क्रियते चेत् वस्तुतः तत्र केचन अत्र छन्दोविशेषाः प्रदर्शिताः, तेषु छन्दस्सु पद्यरचनं न क्लिष्टकरम्। अतः एतादृशविषयाः अहं न केवलं संस्कृतविश्वविद्यालयस्य छात्रान् प्रति इदं करणीयमिति वदामि, ये बहिः छात्राः सन्ति तेषां कृतेपि एते सर्वे कर्तुं शक्यन्ते। तेन ते अग्रे यदा गच्छन्ति अधिकमधिकं कर्तुं शक्नुवन्ति। इदानीं दशकुमारचरितस्य वैशिष्ट्यमेकम् उच्यते, सप्तमोच्छ्वासे ओष्ठ्यवर्णाः न प्रयुक्ताः इति। प फ ब भ म पवर्गः एवं वकारः ओष्ठ्यवर्णः। दशकुमारचरिते तेन सप्तमोच्छ्वासे यत्र कुत्रापि ओष्ठ्यवर्णः न प्रयुक्तः। इदानीम् इदम् उक्त्वा एकं भागं प्रदर्शयामश्चेत्, एवं प्राचीन अस्माकं कालेपि इदम् उच्यमानमासीत्, परन्तु तत् पुस्तकस्य दर्शनार्थं ग्रन्थालयं प्रत्येव गन्तव्यमासीत्। ग्रन्थालये नास्ति चेत् तस्य दर्शनमपि अशक्यमासीत्। इदानीं तु तथा नास्ति, सर्वम् उपलभ्यते। archive.org मध्ये गम्यते चेत् प्रायः सर्वे ग्रन्थाः, प्राचीनाः ग्रन्थाः, यस्य कस्यापि ग्रन्थस्य बहूनि संस्करणानि अपि तत्र लभ्यन्ते। तस्य उपयोगं कृत्वा तस्य अर्थः भवतु वा न भवतु, अत्र पठतु एकं वा द्वयं वाक्यं, द्वित्राणि वाक्यानि पठ्यन्ताम्। अत्र कुत्रापि पवर्गः नास्ति। एतत् अत्यन्तम् आश्चर्यकरं। भवानपि अत्र करोतु, कदाचित् अस्य प्रयोगः एवं कर्तुं शक्यते। एवं संस्कृत अग्रे गच्छति। एवं संस्कृतछात्रान् लक्ष्यीकृत्य बहूनि कर्तुं शक्यन्ते। एवं एते के अभिरुचिजनकानि कानिचित् पाठ्यानि रचितानि सन्ति। यथा श्रीरामस्य विशिष्टाः गुणाः, रामायणे रामस्य गुणाः सन्ति। बहुषु स्थलेषु विदुषां रामगुणान् अधिकृत्य उपन्यासः कर्तव्यः इत्युक्ते प्रायः किं कुर्वन्ति, आदौ एव गुणानाम् आवलिः वर्तते। अयोध्याकाण्डस्य आरम्भेपि गुणावलिः वर्णिता वर्तते, ताम् आश्रित्य कुर्वन्ति। वस्तुतः वयं किञ्चित् श्रमम् ऊढ्वा किञ्चित् कार्यं कुर्मश्चेत् तत्र अग्रे वर्तते। अत्रैव दर्शयामि, अग्रे गच्छतु, बहु अग्रे गच्छतु। तत्र रामस्य विशिष्टगुणाः ये आगताः सन्ति, अग्रे बहु अग्रे गच्छतु, इतोपि अग्रे। तत्र रामस्य अध्ययनसम्बन्धिनः विषयाः अन्यत्र उक्ताः एकत्र। रामस्य वचनं कीदृशमासीत् तदेकत्र। इतोपि अग्रे प्रसङ्गः आगतः इति कृत्वा अत्रैव दर्शयामि इति चिन्तितवान्। तदेकम् आगच्छति, शीर्षिका आगच्छति। अत्र बेङ्गळूरुनगरे पूर्णप्रमति इति काचित् शाला वर्तते। तत्र प्रथमदिनादारभ्य संस्कृतमपि पाठ्यते, अन्यविषयाः अपि पाठ्यन्ते। भारतीयसंस्कृतेः संस्कृतस्य च रक्षणार्थं महान् प्रयत्नः तेन क्रियते। तत्र तेषाम् अनुरोधेन अयं कार्यक्रमः प्रचालितः। तत्र छात्राणां कृते एवं तेषां पितृपोषकाणां कृते। अत्र किञ्चित् अग्रे किमिति चेत् तस्मिन् सन्दर्भे रामस्य गुणाः सन्ति, ये अग्रे देवनागरी लिप्यामपि वर्तते। रामस्य गुणाः, तस्य प्रीतिः कीदृशी आसीत्, एवं केवलम् अत्र पश्यामि। अहम् एतत् सर्वान् प्रति ददामि, सर्वेभ्यः ते उपयोगं कर्तुम् अर्हन्ति। तत्र तेषां दर्शनं कीदृशम्, अग्रे गम्यते चेत् तस्य अध्ययनं कीदृशमासीत्, एवं बहवः विषयाः यदि तत्र सङ्गृह्य दीयन्ते। अत्र एतस्य आधारेण तत्र वर्क्शाप् कृतं, पुनः पुनः तस्य आवश्यकता प्राप्ता। ये नागतवन्तः तेषां कृतेपि करणीयं, तेषां कृतेपि करणीयं। तत्र किं कृतं, रामस्य वचनसम्बद्धाः ये गुणाः सन्ति तेषां विवरणं श्लोकानुसारं 10-15 निमेषेषु क्रियते। अनन्तरं सर्वेषां तेषु मध्ये एव तद्विषये विचारं कर्तुम् अवकाशः दीयते। अनन्तरं एकः द्वौ वा तत्र सभायाम् आगत्य ते किं चिन्तितवन्तः इति वदन्ति। अनन्तरम् अग्रे रामेण किं अधीतं, कथम् अधीतं,
तत्र केचन गुणाः सन्ति अग्रे तत्र अध्ययनस्य विषये अध्ययनः तत्र अधः भवतु। तत्र पश्यन्तु स्वदोषपरदोषवित् पुरुषसारज्ञः आयकर्मणि तत्त्वज्ञः धर्मकामार्थतत्त्वज्ञः इति ये विषयाः सन्ति तत्र अध्ययनं नाम न केवलम् एकस्य शास्त्रस्य साङ्गवेदवित् शास्त्रसारज्ञः इति सन्ति। एवं तेषां विषये किञ्चित् विवरणं दत्त्वा एतस्य समग्रम् अध्ययनं भवति। भवन्तः कस्मिन् कस्मिन् विषये अध्ययनं कृतवन्तः सन्ति, रामस्य अध्ययनं कीदृशं वर्तते इत्यादि तोलनेन सह यदि क्रियते तेषाम् अत्यन्तम् अभिरुचिः जाता। घण्टात्रयम् अयं वर्क्शाप् प्रचलितुम् अर्हति, कार्यागारः अत्यन्तं सफलः भवति। केवलम् अयम् एकः विषयः, एवं बहुषु विषयेषु साम्प्रतिकसमाजस्य यथा पूर्वमुक्तं कुतूहलं वर्तते। अहं न वदामि सर्वेषामपि कुतूहलं वर्तते इति, परन्तु ये 40 सन्ति, येषां पुत्राः 10 वयोधिकाः सन्ति, तेषां जीवने तत्र मौल्यविषये अधिकम् अवगाहनं वर्तते। इदानीं सर्वेषां महत् चिन्ता, अतीव चिन्ता कस्मिन् विषये वर्तते इति चेत् स्वसन्तानस्य संस्कारविषये। टार्गेटेड् आडियन्स् इति कथ्यते खलु। इदानीं सनातनधर्मस्य विषये जागृता वर्तते समाजे। यदि वयं रामायणमहाभारतादौ मौलिकता विषये एवम् अपूर्वाः विषयाः सन्ति इति तेषां यथा अभिरुचिः भवेत्, अल्पे काले तेषां महान् लाभः भवेत्, तथा यदि सङ्ग्रहादिकं कृत्वा वयं प्रस्तुमः तर्हि साम्प्रतिकसमाजे तस्य उपयोगः अत्यन्तम् अधिकः भवितुमर्हति। तत्र मध्ये गतमासीत् आङ्ग्लभाषायां तद्विषये अहं केवलं वदामि। कालिदासस्य विषये कथ्यते, अभिज्ञानशाकुन्तलादीनां विषयः। तत्र इतिहासः अपि बोधनीयः। यदा वैदेशिकाः अत्र आगतवन्तः, प्रथमतः संस्कृततः आङ्ग्लभाषायाम् अनुदितः ग्रन्थः भवति अभिज्ञानशाकुन्तलम्, 200 वर्षेभ्यः प्राक्। तत्र इतिहासे लिखितं जान्स् इति सः न्यायाधीशः आसीत्। सः प्रथमतः तत् प्रकाशितवान्। अनन्तरं तेषां भावना कीदृशी आसीत् इत्युक्ते, भारतस्य पुरतः वयं किमपि न स्मः, अस्माकं किमपि नास्ति, ग्रीक् साहित्यं किमपि नास्ति, अत्यद्भुतं वर्तते भारतम् इत्यादि इत्यादि भावना आसीत्। अनन्तरं राजकीयकारणतः ते एवं भवति चेत् अस्माकं न्यूनता भवति इति विचार्य यदि इतिहासः सम्यक् अवलोक्यते, आरम्भे 15 वर्षपर्यन्तं तेषां दृष्टिः एव अन्या आसीत्, तेषां लेखनं भिन्नमासीत्। अनन्तरं ते परिवर्तितवन्तः। अनन्तरम् आर्याक्रमणवादं कथञ्चित् प्रकल्प्य अस्मदायत्तं सर्वम् इति ते प्रदर्शितवन्तः सन्ति। एवं अभिज्ञानशाकुन्तलं महत्त्वपूर्णम् इति कथनेन सह इतिहासे तस्य महत्त्वं कीदृशं वर्तते इत्यादि संयोज्य वयं पाठयामः तर्हि कुतूहलभरितानाम् आधुनिकजनानां तत्र अभिरुचिः अभिवृद्धा भवति इति अहं वक्तुम् इच्छामि। एवं केवलम् एते केचन प्रयोगाः ये अन्यैः जनैः कृताः सन्ति, तेषां प्रदर्शनमत्र कृतं वर्तते। यथा मया आरम्भे उक्तं, तत्र सङ्गणकस्य परिचयः अधिकः वर्तते इति RTML इति वर्तते। अन्य टैब इदमेकं भवतः किञ्चित् वदामि अनन्तरं। एका परियोजना पेजावर मठाधीशानां श्री विश्वप्रसन्नतीर्थानां सूचनानुसारम् अत्र प्रायः सर्वासु भाषासु इदं प्राथम्येन ईदृश कश्चन उपक्रमः क्रियमाणः वर्तते, संस्कृतभाषायामपि
सब्जेक्ट् ट्यागिङ्ग् विषयाङ्कनम् इति तस्य नाम भवति। तत्र महोदय तत्र शो ट्याग् इति वर्तते, तत्र कोणे कोणे वर्तते। हा हा तत् हा पश्यतु, तत्र किं कृतं, कश्चन विद्वान् पठन् तत्र ये विषयाः सन्ति एवं चिह्नयोः मध्ये कथा इति वर्तते। कथा नारदं प्रति वाल्मीकिमुनेः प्रश्नः। सा कथा वाल्मीकिमुनेः प्रश्नः यत्र समाप्यते तत्र हैश् ट्याग् समाप्ति सूचनार्थं अन्यत् चिह्नं वर्तते। एवं तत्र मध्ये पश्यन्तु रामगुण इति वर्तते। एवं किञ्चित् अग्रे गच्छतु, बहु अग्रे गच्छतु, बहु अग्रे। प्रारम्भे अधिकं नास्ति, केवलम् एवं गुणाः भवन्ति। महोदय अत्र पश्यतु, तत्र उपरि वर्तते खलु, तत् स्वीकृत्य न सैड् बार् हा तत् मध्ये आनयतु। हा तत्र स्थगयति, यत्र कुत्र किञ्चित् उपरि, यत्र बहूनि तत्र पश्यन्तु, सम्बन्धः इति वर्तते, गुण इति वर्तते, व्यक्तिः इति वर्तते, एवं राजधर्मः, व्याकरणस्य विषये यत् किमपि भासते, यद्यद् भासते तत्सर्वं तत्र अङ्क्यते, तत्र चिह्नमध्ये स्थाप्यते। इदानीं भवन्तः जानन्ति समग्ररामायणं समग्रमहाभारतपुराणादिकम् अन्तर्जालमध्ये लभ्यते, विकि सोर्स् मध्ये। तत्र वयं यस्य कस्यापि अन्वेषणं कर्तुं प्रभवामः, परन्तु विषयस्य अन्वेषणं कर्तुं न प्रभवामः। इदानीं तत्र महोदय सर्च् वर्तते खलु, तत्र रामगुण इति लिखति। कीबोर्ड्, तस्य कीबोर्ड् RAMA न RAMA आवश्यकम्। तत् पार्श्वे नोदनं करोतु, तावदेव। ಅಲ್ಲಿ ಪಕ್ಕದಲ್ಲಿದೆ ನೋಡಿ, ಒಂದು ಅದು ಕಾಣ್ತಾ ಇಲ್ಲ ನಿಮಗೆ, ಇಲ್ಲಿ ಬೇಡ, ಅಲ್ಲಿ ರಾಮಗುಣ ಟೈಪ್ ಮಾಡಿದಿರಲ್ಲ ಅದರ ಪಕ್ಕದಲ್ಲಿ, ಅಲ್ಲಿ ಹಳದಿ, ಆರ್ ಕ್ಯಾಪಿಟಲ್ ಇದ್ರೆ ಹಾಗಾದ್ರೆ ಚಿಕ್ಕದು ಮಾಡಿ, ಅದು ಇಲ್ಲ, ಅದಕ್ಕೆ ಅನುಕೂಲ ಆಗಲಿ ಅಂತ ಹೇಳಿ ಒಂದು ಇಂಗ್ಲೀಷ್ ಇರೋದು ಈಗ ಕೊಡಿ। तत्र पश्यन्तु, इदानीं तत्र नारदोक्ताः रामस्य गुणाः, विश्वामित्रकथिताः रामस्य गुणाः, एवं वाल्मीकिकथिताः रामगुणाः, प्रजाकथिताः रामगुणाः, दशरथकथिताः रामगुणाः, प्रजाभिः कथिताः, एवं कैकेयी अन्ते। केवलम् अत्र बालकाण्डस्य अयोध्याकाण्डस्य कस्मिंश्चित् भागः एव अत्र प्रदर्श्यते। कार्यं प्रचलति, मासद्वयानन्तरं तस्य उद्घाटनं भवति, सर्वेषां कृते तत्र उपलब्धिः भवति। तदा एतत् किं भवति, संस्कृते वर्तते, एवं कन्नडभाषायाम्, आङ्ग्लभाषायां, हिन्दीभाषायामपि विषयानुक्रमणि एवं ट्यागिङ्ग् प्रचलति। अनन्तरं जनाः आङ्ग्लभाषायां सः इच्छति चेत्, सः सिटी प्लानिङ्ग् इति कथ्यते चेत् सिटी इति ददाति चेत्, अथवा टौन् इति ददाति चेत्, टौन् विषये रामायणे कुत्र कुत्र वर्तते। इदानीं सः संस्कृतं न जानाति चेत् IIT कान्पुर् जनाः प्रतिश्लोकम् आङ्ग्लानुवादं दत्तवन्तः। इदानीं तस्य आवश्यकता वर्तते चेत् सः तत्र गत्वा, तदपि गोरख्पुर् रामायणपाठः एव वर्तते, अत्रापि स एव स्वीकृतः वर्तते, अतः संख्या समाना भवति। ते तत्र गत्वा तस्य उपयोगं कर्तुं शक्नुवन्ति। एवं साम्प्रतिकसमाजे ये जनाः संस्कृते अनुरागवन्तः सन्ति, स्वस्वक्षेत्रे ते यत् कार्यं कुर्वन्ति तद्विषये यदि ते प्राचीनग्रन्थानाम् उल्लेखं द्रष्टुम् इच्छन्ति
तर्हि तस्य आनुकूल्यं करोति इयं परियोजना। एवं केवलं रामायणस्य विषये इयं योजना आरब्धा वर्तते। एवम् अन्यान्यग्रन्थाः अन्यान्यसंस्थाः यदि अन्यान्यग्रन्थेषु पुराणादिषु सर्वत्र लभ्यते, यदि पश्यामः इतः 10 वर्षानन्तरं समग्रसंस्कृतसाहित्यस्य रसगङ्गाधर इत्यादि समग्र अलङ्कारशास्त्रस्य एवं मार्गणार्थं विषयाः उपलभ्यन्ते, तर्हि भारतीया मनस्थितिः नूनं परिवर्तिता भवति। जनाः कुतूहलिनः सन्ति, ते तस्य उल्लेखान् तत्र प्रदर्शयन्ति। एतदर्थं यद्यपि अयं विषयः मनसि 20 वर्षेभ्यः अधिकतरमेव आसीत्, परन्तु एतदर्थं साफ्ट्वेर् कर्तुम् अग्रे अल्पमूल्येन कर्तुं केपि सन्नद्धाः नासन्। कश्चन अत्यन्तं युवा, केवलं 24 वर्षीयः कश्चन युवा, सः किमपि चालेञ्ज् ददातु आचार्य इति आगतवान्। तस्य कृते इदं दत्तं, सः एतत् निर्माय दत्तवान्। अतः आरम्भे एव वर्तते, यदि बहवः जनाः आगच्छन्ति अत्र परिष्कारः अत्यन्तं सौन्दर्येण तस्य दर्शनम् इत्यादि कर्तुं शक्यते। अहम् उपसंहारं करोमि। मम कथनस्य सारः अयं वर्तते यत् संस्कृतकाव्येषु निस्सीमा सर्वाङ्गीणा सार्वकालिका दृष्टिः वर्तते। सार्वकालिकानि प्रयोजनानि अपि सन्ति, प्रयोजनस्य आवश्यकता अपि वर्तते। साम्प्रतिकसमाजेपि जनानाम् अभिरुचिः वर्तते। तदर्थम् अस्माभिः किञ्चित् पृथक् प्रयत्नः कृतश्चेत् तदा आधुनिकभारतस्य निर्माणे संस्कृतज्ञानां योगदानम् अधिकं भवितुमर्हति इत्युक्त्वा अहं विरमामि। अस्मिन् विषये जिज्ञासाः वर्तन्ते चेत् छात्राः प्रष्टुं शक्नुवन्ति उक्तेषु विषयेषु। सुदूरादागत्य उद्बोधनं कृतवद्भ्यः आचार्येभ्यः तिरुमलाचार्य पी कुलकर्णिवर्येभ्यः सान्दर्भिकं धन्यवादान् समर्पयामि। इदानीम् अभ्यागतानां सम्माननकार्यक्रमः, तदर्थं प्राचार्यान् प्रार्थये स्यूतं दत्वा सम्माननं कुर्वन्तु इति। अस्माकं विश्वविद्यालयस्य कश्चन नियमः अस्ति, इदानीं राङ्कवादी प्रदानं कर्तुं न शक्यते इति। अतः तेन फलानि स्यूतः पुस्तकानि दत्वा विदुषां सम्माननं क्रियते। धन्यवादः। इदानीं परिसरनिदेशकान् प्रार्थये अध्यक्षपणित्या अस्मान् अनुगृह्णन्तु इति। ॐ यं शैवासमुपासते शिवेते ब्रह्मेति वेदान्तिनो बौद्धा बोधयते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैन शासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं प्रिया सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम। मान्याः अद्यतन कार्यक्रमस्य मुख्यातिथयः उद्घाटकाः
बेङ्गलूरुतः समागताः श्रद्धेयाः तिरुमलाचार्याः पी कुलकर्णी महोदयाः कार्यक्रमस्यास्य समन्वयकाः आचार्याः राघवेन्द्र भट्टवर्याः अस्मत् सौभाग्यात् समुपस्थिताः परिसरस्यास्य प्राचार्यवर्याः सस्वामिकाः श्रीमत्यः राधा महोदयाः संगोष्ठ्याः अस्याः संयोजकाः विनय कुमार कोम्पेल्ली वर्याः संचालकाः डॉक्टर श्रीकर महोदयाः विभागीयाः विद्वांसः अत्र समवेताः सभ्यागताः अभ्यागताः प्रतिभागिनः प्रेयांसः छात्राः छात्र्यः तथा च अस्मत् सहयोगिनः कंप्यूटर विशेषज्ञाः रविसप्रभृतयः वस्तुतः अत्यन्तं सुअवसरः सौभाग्यस्य अवसरः यत् अस्यां संगोष्ठायां श्रीमत् सदृशाः कुलकर्णी महोदय सदृशाः विद्वांसः अस्माभिः सम्प्राप्ताः। इदानीं श्रुतम् अस्माभिः एतेषां वैदुष्य पूर्णम् उद्बोधनं नूनमेव अस्माकं ज्ञानवर्धकम् अस्माकं छात्राणां कृते उपकारकं श्रीमताम् उद्बोधनम् अस्ति। एतत् धेतोः श्रीमतां परिसरपक्षतः समितिपक्षतः आधमार्ण्यं कार्तज्ञं च व्याहरामि विशिष्य। वस्तुतः अहं ज्योतिषछात्रः नास्मि साहित्यछात्रः, किन्तु विदुषां सान्निध्यं भवत्येव किमपि वक्तुम् इच्छामि। जानन्ति भवन्तः साहित्यम् अस्माकं यदा वेदस्य 6 अंगेषु अंगानां शास्त्राणाम् अंगशास्त्राणां गणना भवति तत्र कुत्रापि नास्ति अस्य साहित्यस्य गणना इति वदन्ति केचित्, किन्तु वस्तुतः मम चिन्तनम् एवमस्ति साहित्यं विना तो किमपि शास्त्रं भवितुं नैव शक्यते। साहित्यं तु हृदयमस्ति न तु अंगम्। किमपि शास्त्रं भवतु, शास्त्रं नाम तत्र वेदपुरुषस्य अंगानि सन्ति, तत्र चेतनायाः प्रसारः अत्र साहित्यशास्त्रेणैव। साहित्यशास्त्रं यदि न स्यात् तदा कस्यापि शास्त्रस्य किं ज्योतिषं तु अत्यन्तं उच्यते यत् शुष्कं शास्त्रम् अस्ति, व्याकरणं शुष्कं शास्त्रम् अस्ति, किन्तु तत्र साहित्यं यदि भवति तदा वस्तुतः शुष्कत्वं न भवति तत्र। अतएव किमपि शास्त्रं भवतु तत्र साहित्यशास्त्रं तु अस्त्येव इति मम चिन्तनं। वदन्ति विद्वांसः अपि साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छ विषाणहीनः। यदि चेत् साहित्यं न स्यात् तदा किमपि शास्त्रं कश्चन जनः
तत्र पुच्छविषाणहीनः पुरुषः एव। एवं साहित्यशास्त्रस्य काव्यशास्त्रस्य यत् महत्त्वमस्ति तत् प्रत्यक्षमेव अस्ति। काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्, माने बुद्धिमान् कः? यः खलु काव्यशास्त्रयोः चिन्तनं करोति। यदि चेत् न चिन्तनं तदा सः बुद्धिमान् नास्ति। एतेन माने तत्र काव्यशास्त्रम् अतिरिच्य किमपि शास्त्रं भवतु, कश्चन जनः वा भवतु, तस्य महत्त्वं न भवति। अतः काव्यशास्त्रं तु सर्वत्रैव अस्ति। वेदे अथवा वेदांगेषु सर्वत्रैव साहित्यशास्त्रस्य काव्यशास्त्रस्य तु स्थितिः अस्त्येव। एवं हि तत्र अस्माकं विद्वद्भिः अस्याः संगोष्ठ्याः तत्र संस्कृत काव्यानि असाम्प्रतिक समाजोपयोगः इति विषयः कल्पितः अस्माकं विद्वद्भिः। साहित्य विद्या शाखायाः विद्वद्भिः एवं यत् चिन्तनं कृतं तत्र वस्तुतः स्पष्टमस्ति यत् साम्प्रतिक समाजे अथवा पुरातन समाजे सर्वदैव अस्य उपयोगः अस्त्येव। साहित्यशास्त्रं विना साहित्यशास्त्रम् अतिरिच्य समाजः नैव प्रभवति। अतः माने यतः कथयति एकं माने तत्र काव्यानि यावन्ति सन्ति तानि सर्वाणि एव समाजोपयोगीनि सन्त्येव। बहु न वक्तुं शक्नोमि यतः अहं विशेषज्ञः नास्मि, किन्तु भवद्भिः सर्वैः छात्रैः विदुषां कृते नास्ति इति उद्बोधनम् अस्माकं छात्राणां कृते अस्ति। तत् जानन्ति अस्माकं छात्राः समये यत् कादम्बरी काव्यमस्ति, महाकाव्यमस्ति, तत्र बाणभट्टस्य कादम्बरी अस्ति। तत्र शुकनासोपदेशः मन्ये छात्रैः पठितः स्यादेव। कथम उपयोगी अस्ति? तत्र शुकनासोपदेशः, शुकनासः अस्ति तारापीडस्य मंत्री। तारापीडः राजा अस्ति, तस्य पुत्रः चंद्रापीडः अस्ति। काव्यमाध्यमेन कथम उपयोगी अस्ति? समाजे तु अस्माकं छात्राः अपि सामाजिकाः एव सन्ति। छात्राणां कृते, युवकानां कृते तत् कथं महदुपयोगी अस्ति यत् तत्र प्राचीन परंपरा अस्ति आसीत् यत् यदा राजकुमारः यः भवति स्म तस्य कृते गुरुः मंत्री वा उपदेशं करोति स्म राज्याभिषेकात् पूर्वं। तस्मिन्नेव क्रमे सः तारापीडः नियं पुत्रं चंद्रापीडं प्रेषयति शुकनासं प्रति। शुकनासः मंत्री आसीत्, स च शुकनासः उपदेशं करोति। कथयति तात चंद्रापीड विदित वेदितव्यस्याधीत सर्वशास्त्रस्य ते नाल्पमप्युपदेष्टव्यमस्ति केवलं च निसर्गत एव अभानुभेद्यमरत्नालोक छिद्रम प्रदीप प्रभे मतिग्रहणं तमो यौवन प्रभवम् अपरिणामोपसमो दर्प अपरिणामोपसमो माने अनंजनवर्ति साध्यमपरम ऐश्वर्यतिमरान्धतम। अर्थात यौवनं किं? युवकः अस्ति चंद्रापीडः, तस्य चंद्रापीडस्य मनसि कः विकारः भवितुमर्हति यतः राज्ञः कृते कश्चन विकारः न स्यात् इति कृत्वा उपदेशं करोति। ये विदित वेदितव्यस्य अधीत सर्वशास्त्रस्य ते न अल्पम् अपि उपदेष्टव्यमस्ति केवलं निसर्गत एव अभानुभेद्यम् अरत्नालोकछेद्यम् अप्रदीप प्रभापनीयम् अतिग्रहणं तमः यौवन प्रभवम् यदस्ति तस्य कृते अहं किमपि
उपदिशामि। अतः अर्थात यौवन प्रभवेन तमसा तत्र सावधानेन भाव्यम एवं उपदिशति। पुनः धन जन्यम अपि तमः आगच्छति, अंधकारः आगच्छति। तत् अर्थात तत्र पुनश्च कथयति यत् यौवनारंभे च प्रायः शास्त्रजल प्रक्षालन निर्मलापि कालुष्यमपि याति बुद्धिः। अतएव यौवनारंभ जन्य दोषैः अपि सावधानेन भाव्यम्। एतत् सर्वं काव्यम् अस्माकं यदस्ति तत् समाजोपयोगी अस्त्येव बहुविध। अत्र तु अहं तु ज्योतिर्विद् अस्मि, बहु तत्र शास्त्रं न जानामि, किन्तु तत्र साहित्यशास्त्रस्य उपयोगिता तु अत्यन्तं। तत्र उत्तररामचरितं महाकवि भवभूतेः अस्ति, तत्र षष्ठः अंकः अस्ति। तत्र लवकुशयोः तद् लक्ष्मणेन सह युद्धं भवति। तत्र युद्धक्रमे युद्धवर्णनम् अस्ति यत् झणझणित कंकण क्वणित किंकणी कंग धनुर्धुनद गुरुगुणात नीकृत कराल कोलाहलम वितत्ति कीर्तो शरणविरतं पुनः सूर्योर विचित्रम् अभिवर्तते भुवन भीममायोधनम्। एतत् युद्धस्य वर्णनमस्ति। तेन नभस्थितौ विद्याधरी च उभौ अपि गच्छन्तौ भवतः। तदा विद्याधरी महिला अस्ति, सा तस्याः मनसि भीतिः जायते। अहो किं भवति भो, यतः तादृशं युद्धं भवति तयोः उभयोः पक्षयोः मध्ये, येन सा भीता भवति। तदा माने विद्याधरं प्रति सः गच्छति, प्रभो रक्षतु माम्, एवं कथं भवति, अग्नि वर्षणं जायते, किं जायते। तदा तत्र महाकविः कथयति यत् न किञ्चिदपि तत्र यदा विद्याधरम् आलिङ्गति सा, तदा मनसि सांत्वना जायते, अहो अहं रक्षिता अस्मि। वस्तुतः किमपि न करोति सः विद्याधरः, आकाशे या स्थितिः अस्ति सा अस्ति, किन्तु तस्य हृदि सन्तोषः जायते, मनसि भावना जायते, अहं रक्षिता अस्मि। इदानीं पत्युः समीपं पत्युः निकषा आगत्य पतिं निकषा आगत्य एवं तत्रैव कथयति महाकविः भवभूतिः, न किञ्चिदपि कुर्बाणः सौख्यैर्दुःखान् व्यपोहति तस्य किमपि द्रव्यं यो हि यस्य प्रियो जनः। अर्थात किमपि न करोति तथापि सा चिन्तयति अहं रक्षिता अस्मि पतिना। एवं अस्माकं यत् शास्त्रमस्ति साहित्यशास्त्रं तत्तु लोकोपयोगी अत्यन्तम् अस्ति, व्यावहारिकम् अस्ति। अस्माकं कुत्र काव्यं यशसेर्थ कृते व्यवहार विदे। काव्यं किं नाम काव्यं, यशसे यश प्राप्तिः भवति, अर्थ प्राप्तिः भवति, व्यवहार ज्ञानं भवति। एतत् सर्वं तु सामाजिकं ज्ञानमेव अस्ति। अतएव काव्यं तु अत्यन्तं लोकोपकारकं काव्यानि सन्त्येव। अतः अधिकं किं वच्मि, अस्माभिः तु श्रुतं श्रीमताम् उद्बोधनं शास्त्रज्ञानम्। अतः एतेषां ज्ञानस्य समक्षे अहं न किमपि अधिकं वक्तुं शक्नोमि। अतः सर्वेषाम् अस्माकं ये छात्राः सन्ति एकं तु चिन्तनं इदानीं श्रुतं श्रीमद्भिः, यदा छात्राः पृष्टाः यत् अत्र कः छन्दः जानाति, मन्ये एकः द्वौ वा छात्रौ हस्तोत्थापनं कृतौ तत् श्लोकरचनायां। तत्तु चिन्तायाः विषयः एवं मास्तु। श्लोक तत्र सर्वप्रथमम् अनुष्टुप् छन्दो ज्ञानं तु सहसैव भवति। तदधिकृत्यापि अत्र कश्चन यदि काचन कक्षा भवति एवं कर्तुं शक्यते। केवलम् एकस्य श्लोकस्य अनुगमनेन तत्र किमस्ति, अनुष्टुप छन्दसः श्लोकः कः अस्ति, लक्षणं। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघु पंचमं द्विचतुः
पादयोः हरस्वं सप्तमं दीर्घमन्वयोः। एवं यदि सम्यक्तया एकवारं पाठयामः, गुरुवः पाठयन्ति, तो अनुष्टुप् रचना तु सहसा एव भवितुमर्हति। अस्माकं छात्राः तथा संस्कारिणः सन्ति, एवं प्रयासः कर्तव्यः। अधिकाधिकं छात्राः तत्र श्लोकरचनायां प्रवीणाः, विशिष्य अस्माकं साहित्यछात्राः ये सन्ति तेषां कृते अत्यन्तम् आवश्यकमेव। अतएव अस्माकम् आचार्याः तत्र कल्पयन्तु यत् कुत्रापि अस्मिन् क्रमे अपि भवितुमर्हति अथवा अतिरिच्यापि इत्येव कथित्वा सर्वान् प्रणम्य शिष्यान् आशीर्वाद्य विरमामि विस्तरात्। स्व अध्यक्षपणित्या अस्मान् अनुग्रहीतवन्तः निदेशकाः, तेषां कृते सान्दर्भिकं धन्यवादं समर्पयामि। इदानीं धन्यवादसमर्पणार्थं कार्यक्रमस्य अस्य संयोजकान् विनयकुमारवर्यान् प्रार्थये। व्याख्या मुद्राक्षमाला कलशसुलिखितैः राजदम्भोजपानिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मूकेभ्योऽप्यार्द्रचित्ता दिशति करुणया याजवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभुन्निवासा वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभुन्निवासा वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभुन्निवासा। जगद्गुरूणां पादारविन्दयोः साष्टाङ्गप्रणामान् समर्प्य सभामेनां नमस्कृत्य सरस्वती स्वरूपिणी दिनद्वयव्यापिन्यां राष्ट्रीयसङ्गोष्ठ्यां समुपस्थितान् अध्यक्षान् समाहूतान् आचार्यवर्यान् तिरुमलाचार्य कुलकर्णी वर्यांश्च प्रणम्य साहित्य विद्याशाखायाः समन्वयकान् आचार्यान् राघवेन्द्रभट्टान् च प्रणम्य समाहूताः राधावर्याः श्रुतकीर्तिमहोदयाः अन्याश्च अत्र उपस्थितान् सर्वान् विदुषः नत्वा छात्रान् मनसि निधाय संगोष्ठ्याः विषयः वर्तते संस्कृतकाव्यानि साम्प्रतिकसमाजोपयोगः इति। संस्कृतकाव्येभ्यः किं प्रयोजनं कः लाभः इति साम्प्रतिके समाजे अयं प्रश्नः उत्थाप्यते सर्वत्र। पुरा तावत् एतादृशस्य प्रश्नस्य अवसरः एव आवश्यकता एव नासीत्। तत्र पुरा वेदविद्या शास्त्रविद्या एव आसीत्, अधुना तावत् आधुनिकविद्या एव। संस्कृतकाव्यपठितारः पाठयितारश्च संस्कृतकाव्येभ्यः बहुविधानि प्रयोजनानि प्राप्नुवन्त्येव, परन्तु संस्कृतकाव्यानि साम्प्रतिके समाजे कथम् उपयोगीनि भवन्ति, सामाजिकान् कथम् उपकुर्वन्ति, सर्वेपि सामाजिकाः संस्कृतकाव्यानाम् उपयोगितां जानीयुः इति आकाङ्क्षां पूरयितुमेव इयं संगोष्ठी साहित्यविद्याशाखया आयोज्यते। क्षेमार्थं सर्वशास्त्राणि निर्मितानि मनीषिभिः तस्मात् स सर्वशास्त्रज्ञः यस्य शान्तं मनः सदा। अपि च ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयश्च। एवं वस्तुतः किमपि कारणं विना एव इतः पूर्वं
काव्याध्ययनं शास्त्राध्ययनं वेदाध्ययनं भवति स्म, परन्तु अधुना समाजः संस्कृतात् संस्कृतकाव्यात् शास्त्राच्च किमपि वाञ्छति। अतः अत्र बहवः विद्वांसः आगताः वर्तन्ते। अपि च आदिराज यशोबिम्बं प्राप्य वाङ्मय दर्पणं तेषाम् असन्निधानेऽपि न स्वयं पश्य नश्यति। प्राचीनानां श्रीराम प्रभृतीनां राज्ञां यशोबिम्बानि वाङ्मयम् इति दर्पणं प्राप्य तेषां शरीरत्यागानन्तरमपि अनश्यन्ति तिष्ठन्ति। तदानीन्तन प्रजाजीवनचरित्रं सामाजिकपरिस्थितीनां बाह्यचित्रणमेव दर्शयति। काव्यानि तावत् आन्तरङ्गिकपरिस्थितिमपि चित्रयन्ति। अतः एतादृशान् विषयान् बोधयितुम् अत्र अस्माभिः अस्याः संगोष्ठ्याः कुञ्चिकाभाषणं प्रदातुं च के विशिष्टाः विद्वांसः आह्वातव्याः इति चिन्तनवेलायाम् अस्माकं साहित्यविद्याशाखायाः समन्वयकाः आचार्याः राघवेन्द्रभट्टवर्याः एतेषां महानुभावानां नाम सूचितवन्तः। ते वर्तन्ते आचार्याः तिरुमलाचार्याः पि कुलकर्णिवर्याः। यदा दूरवाणीम् अहम् अकरवं झटित्येव ओम् इति अङ्गीकृतवन्तः। पुनः एतावत्पर्यन्तम् अनाहूताः अमुं परिसरं प्रति ये नागताः तादृशाः विद्वांसः एव आह्वातव्याः इति अस्माकम् इच्छा आसीत्। यदा अस्माभिः ते प्रार्थिताः तदानीं झटित्येव अङ्गीकृतवन्तः। अङ्गीकृत्य अस्याः संगोष्ठ्याः कुञ्चिकाभाषणं दत्त्वा अस्मान् अनुगृहीतवन्तः। तैः यः विषयः प्रतिपादितः वर्तते भवद्भिः सर्वैः सम्यक् अवगतः एव। तेषां चिन्तनम् इत्युक्ते वयं संस्कृतज्ञाः सामाजिकानां कृते किं कर्तुं वयं शक्नुमः। अधुना तावत् सर्वेपि युवानः तावत् चित्राणि दृष्ट्वा तत्रत्यं व्यवहारम् अधिगच्छन्ति। पूर्वस्मिन् काले तावत् काव्यानि पठित्वा नाटकानि दृष्ट्वा तत्रत्यान् रामादीन् नायकान् दृष्ट्वा तेषां गुणान् स्वात्मनि आरोपयन्ति स्म। अतः तत्र तेषां परियोजना या वर्तते अत्यद्भुता वर्तते। रामस्य गुणाः कीदृशाः केन केन कथम् उक्ताः। अत्र रामस्य गुणाः तावत् आन्दृशंस्यम् अनुक्रोशः श्रुतं शीलं दमश्यमः राघवं शोभयन्त्येते षड्गुणं पुरुषोत्तमम्। यस्मिन् कस्मिन्नपि काव्ये कस्यापि वा नायकस्य ते कीदृशाः गुणाः वर्तन्ते इति एवं एतादृशः तैः महान् प्रयासः क्रियते। एतद्वारा सामाजिकानां कृते महान् लाभः भवति। संस्कृतकाव्येभ्यः कीदृशः उपयोगः भवति इति ते अवश्यं ज्ञास्यन्ति इति एवम् अतः तादृशम् उत्तमं कुञ्चिकाभाषणं दत्त्वा अस्मान् अनुगृहीतवन्तः। अपि च तेषां तत्र कुञ्चिकाभाषणे कुन्तकाचार्येण प्रतिपादितं काव्यलक्षणं किञ्चित् उक्तं। यद्यपि षट्प्रयोजनानि मुख्यानि वर्तन्ते तत्र व्यवहारज्ञानं यद् वर्तते तद् अत्यन्तं मुख्यमिति एतद् वस्तुतः काव्येभ्यः अधुना तावत् अस्मिन् काले संसारजीवने बहुविधाः क्लेशाः वर्तन्ते। तत्र कारणं व्यवहारज्ञान अभावः एव। यदि काव्यानां ज्ञानं सुष्ठु भवति चेत्
अधुना पत्रिका वयं पश्यामः कीदृश्यः दुर्घटनाः तत्र दृश्यन्ते। अतः तेषां यद् व्याख्यानम् आसीत् तद् अत्यन्तम् उत्तमं। तेन व्याख्यानेन वयम् अत्यन्तं सन्तुष्टाः उपकृताः इति वयं मन्यमानाः। आचार्येभ्यः कुलकर्णिवर्येभ्यः नमोवाक पुरस्सरं धन्यवादान् समर्पयामः। अपि च अस्माकं निदेशकवर्याः दैवज्ञाः, उत्तमाः गायकाः, सात्विकाः, काव्यज्ञाश्च। यदा एकस्मात् मासात् प्रागेव अस्माकं साहित्यविद्याशाखायां संगोष्ठी सञ्चालनीया इति यदा अस्माभिः निवेदनं कृतं तदानीम् आरभ्य उत्तमं मार्गदर्शनं कृत्वा अस्मान् अनुगृहीतवन्तः वर्तन्ते एते। अतः तेभ्यः नमोवाक पुरस्सरं धन्यवादान् समर्पयन् स्यूतं दत्वा फलानि च दत्वा तेषां कृते धन्यवादान् समर्पयामः। आचार्येभ्यः, हंसवर्धावर्येभ्यः, अस्माकं साहित्यविद्याशाखायाः अस्माकं साहित्यविद्याशाखायाः समन्वयकाः वर्तन्ते आचार्याः राघवेन्द्रभट्टवर्याः। संगोष्ठ्याः विषयचयने अपि च संयोजने च कारणीभूता भवन्ति राघवेन्द्रभट्टवर्याः। तेभ्यः अपि धन्यवादान् समर्पयामि। अस्माभिः आहूताः वर्तन्ते प्राचार्यचराः अस्य परिसरस्यैव राधामहोदयाः, अपि च श्रुतकीर्तिमहोदयाः, अपि च पल्ला लोकेशः, अवधानी सूर्यहेब्बारः, विशिष्टाः विद्वांसः नानाप्रदेशेभ्यः अस्माभिः आहूताः वर्तन्ते। तेभ्यः सर्वेभ्यः अपि धन्यवादान् समर्पयामि। छात्रान् एवं सूचयामि, अत्र एतत् सत्र उद्घाटनसत्र समाप्ते परं तत्र पानीयव्यवस्था वर्तते। झटिति पानीयं स्वीकृत्य पुनः अत्र विदुषां पत्र प्रस्तुतिः भवति, पञ्जीकरणमपि भवति। एकैकः गत्वा पञ्जीकरणं कृत्वा आगत्य अत्र उपविश्य किं के विद्वांसः किं कथयन्ति इति लिखेयुः। सर्वेपि अत्र विदुषां कथनं सर्वेपि शृणुयुः छात्राः। यद्यपि अस्याः संगोष्ठ्याः प्राणभूताः भवन्ति भवन्तः एव छात्राः। अतः भवद्भ्यः छात्रेभ्यः सर्वेभ्यः धन्यवादान् समर्पयामि। अपि च सुचारुतया सञ्चालनं कृतवते आयुष्मते श्रीकराय अपि धन्यवादान् समर्प्य अहं विरमामि। धन्यवादः। शान्तिमन्त्रेण उद्घाटनसत्रस्य समापनं भवति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।